యుపురాధీశం విష్ణు నారాయణం హరిం వాసుం జగన్నాథం కృష్ణం వందే జగత్ శ్రీమన్నారాయణీయము ప్రథమస్కంద పరిచ్ఛేదము మూడవ దశకము భక్తిస్వరూపవర్ణనము భక్తికై ప్రార్థనా पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरदकथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगतसर्वाभिलषितान् गदक्लिष्टम् कष्टम् तव चरणसेवा अनासक्तम् चित्तम् भवति बत विष्णो कुरुदयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहम् गायम् गायम् कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न ना के के लोकेऽस्मिन् अनिशमयि शोकाभिरहिता भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारु जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति श स्वैरम् सततपरिनिर्भात किमपरम् भवद्भक्ति स्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनम् नैगमवचोः भवेन्मिथ्यारथ्य पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमने पुनश्चान्ते स्वान्ते विमलपरिबोधोदय मिलन् महानन्दाद्वैतम् दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान्मे कुरुचरणयुग्मम् धृतरसम् भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयम् तद्रूपम् परमरसचिद्रूपमुदयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षशृणि यथा विस्मर्यासं दुरुपशमपीडा मरुद्वेहाधीशत् वै खलु पराञ्चोऽपि सुखिनो भवत् स्नेहीसोऽहम् सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद् प्रशमयन् भवद्भक्तोत्तम् सम् झटिति कुरु माम् किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदयात् अहं तावदेव प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तम् नतिनुतिनिषेवा विरचयन् श्रीहर एम्